प्रेणुमस्तत्र भवानी सहचरमीशानमिन्दुकण्ठधरं शृङ्गारनायिकमनो शीलनभाजोऽपि भृङ्गिनन्दिमुखान् तस्य इणवाहनयोजनदूरे वन्दे मनोमयं वप्रम् अङ्कुरन्मणिकिरणा मन्तरकक्ष्यां च निर्मलामनयोः तत्रैवामृतवापीं तरलतरङ्गवलीढतटयुग्मां मुक्तामयकलहंसी मुद्रितकनकारविन्दसन्दोहां शक्रोपलमयभृङ्गी सङ्गीतोन्मेषघोषितदिगन्तां काञ्चनमयाङ्गविलसत् कोरण्डवषण्डताण्डवमनोज्ञां कुरु विन्दात्मकहल्लका कोरकसुषमासमोहपाटलितां कलये सुधास्वरूपं कन्दलितामन्दकैरवामोदां तद्वापि कान्तराळे तरळे मणिपोतसीं निविहरन्तीं सिन्धूरपाटलाङ्गीं सितकिरणाङ्कुरकल्पितवतंसां पर्वेन्दुबिम्बवदनां पल्लवशोणाधरस्फुरितहासां कुटिलकबरीं कुरङ्गी शिशुनयनां कुण्डलस्फुरद्गण्डां निकटस्थपोतनिलयः शक्तिक्षयविधृतहेमशृङ्गजलैः परिषिञ्चन्तीं परितः तारां तारुण्यगर्वितां वन्दे प्रागुक्तसङ्ख्ययोजनदूरे प्रणमामि बुद्धिमयसालम् अनयोरन्तरकक्ष्याम् अष्टापदरूपमेदिनीरुचिरां कादम्बरीनिधानां कलयाम्यानन्दवापिकान्तस्यां शोणाश्मनिवहनिर्मिता सोपानश्रेणिशोभमानतटाम्